श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीकृष्णाष्टकं। श्रियाश्लिष्टो विष्णुः स्थिरिसर्वपुर्वेदविषयो द्यां साक्षी सूद्धो हरिहरसुरसन्तापजनयनः गदीसङ्गीचक्री विमलवनमाली स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णनोक्षिविषयः। यदः सर्वं जातं व्यतनिलमुख्यं जगदिदं स्थितितौ निशेषं यो वदि निजसुगां सेन मधुहा लये सर्वं स्वस्मि न हरति कलया यस्तु स विपुः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः। असुनायं यातौ यमनियममुक्त्यै सुकरणैः नृत्येदं सिद्धं हृदि विलयमानीय सकलं यमीट्यं पश्यन्ति प्रवरमदयो मायिनमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः। पृथिव्यां दिष्टन्यो यमयति महीं वेद नथरा यमित्यादौ वेदो वदति जगदामि सममलं नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः। महेन्द्रादिदेवो जयति तिदि जान्या यस्य बलतो न कस्य स्वातन्तर्यं क्वचिदपि करुतौ यत्कुरुतिमृते कविता त्वाते गर्भं परिहरति योऽसौ विजयिनः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः। विना यस्य ध्यानं वरजति पशूतां सुकरमुखां विना यस्य ज्ञानं जनिमृतिभयं याति जनता विना यस्य संवृत्त्या कृमिसदजनिं याति स विपुः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः। नरादङ्गे त्वङ्गः शरणशरणो प्रान्तिहरणो गगनश्यामो वामो व्रजशिशुवस्योजर्जनसकः स्वयंभूतानां जनक उचिदासार सुखदः शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः। यदा धर्मक्लानि रद्भवति जगतां क्षोभकरणी तथा लोकस्वामी प्रकटितवपु सेतुतृगजः सदां ताता स्वेच्छो निगमगणगीतो प्रजपति शरण्यो लोकेशो मम भवतु कृष्णोक्षिविषयः। इति हरिरखिलात्मारादिशङ्करेण श्रुतिविसुतगुणोऽसौ मातृमोक्षार्थमात्यः यदि वरनिकटे श्रीयुक्त आविर्बभूव स्वगुणवृत उदार सङ्गचक्राब्जहस्तः। इति श्रीकृष्णाष्टकं समाप्तम्।